திருச்சிற்றம்பலம். தென்னாடுடைய சிவனே போற்றி, எந்நாட்டவர்க்கும் இறைவா போற்றி போற்றி. ஸ்ரீஹாலாஷ்ய மாகாத்மியம் 12வது தசகம். வேகவத்யாநயனம். द्वादशोऽध्यायः. अगस्त्यः अन्नगर्धानाभगां च यया जनयतीश्वरः तां लीलां सम्प्रवक्ष्यामि श्रवणादगहारिणीं। कुण्डोदरस्य भूतस्य भुक्तस्यैवं बहूनि च महती क्षुण्णनष्टाभूत्पटापग्निर्यथा तथा जज्वालास्यतोरान्तस्तौ विभावसुरनर्कलः तत्समापन्नसन्तापदीनाननतनुच्छविः हालास्य नायकं देवं सम्प्राप्य प्रणिपत्य च अतिनिम्नोदरो भूतः प्रार्थयामास भूतपम्। देवदेव कृपाराशे सर्वानुग्रहतत्पर मदीयां शृणु विज्ञप्तिं महाराज महेश्वर। अद्य संवर्धिताक्षुन्मे भूदेशात्यल्पभोजनात् यथा तुलस्य सम्पातो ज्वलितस्य विभावसोः ये दूर्षिषकृशानोश्च यथा तैलस्य बिन्दवः तथा भवति यो भुक्तः सोन्नरशारको मया पुनश्च तण्डुलाद्यानि भक्षितानि मयाद्य च तथापि तृप्तिर्न भून्मे न जाने तस्य कारणम्। मम जठारवह्नेश्च महत्या ज्वालयाधुना इन्द्रियाण्यपि दह्यन्ते वनानेव दवाग्निना। पुरा सायकसम्पातात् त्रिपुरन्तु यथा तव तथैव मम कुक्षिस्तवह्निना पीडितोऽस्म्यहम्। रक्ष रक्ष महादेव रक्ष रक्ष कृपानिधे रक्ष रक्ष पुराराते रक्ष मां सुन्दरेश्वरः। क्रोशद्वेवं कुण्डकुक्षावती पर्याकुलात्मनि तथा तटातका देवी महिला मारवैरिणः। वामनं भूतमालोक्ये महाक्षुत्परिपीडितं परिम्लानमुखं निम्नकुक्षिं भक्षणवर्जितं प्रार्थयामास भर्तारं तद्भुडक्षुनिवृत्तये। स्वामिन्मननाथ भूतेश लोकानुग्रहतत्पर येन केनाप्युपायेन क्षुद्बातशान्तिरस्यतो भवतीह तथा सद्य कुरु कर्म महाद्भुतम् इति देव्या प्रार्थितः सन् मधुरापुरनायकः सुन्दरेश शुराधीशो भक्ताधीनो भवार्तिः स्वापिन्नामन्नपूर्णां च स्मृत्वा शक्तिं सदाशिवः कदाचिदक्षयं प्राप्तान् तदिमिश्रान्नपूरितान् पुरतः शानगर्तांश सृष्टवात चतुरक्षणात् अतिनिम्नं कुक्षितेशं दर्शयित्वा पुरस्थितम् कुण्डोदरं समाहूय भक्षयेति समादिशत् इत्याख्यां देवदेवस्य लब्ध्वा गर्भधराकृतिः समीपन्नगर्तानां सम्प्राप्य सहसा बली सुप्रीतस्य सुखासीनो भूत्वा भोक्तुं समुद्यतः आस्यं तद्विवृतं कृत्वा
त्वरितः पर्वतोपमैः चतुर्भिः कबलैः स्वस्य पाणिभ्यां परिकल्पितैः ततन्नमखिलं भुक्त्वा भूतपश्चादृशान्वितः तटाकनां च वापीनां कूपादीनां च शम्भरम् भित्त्वापि भूयसदृशितो वारिवारिति शङ्कर भूतसम्प्रार्थयामास भूतेशं सुन्दरेश्वरम् तदा सुन्दरपाण्ड्येशः सर्वज्ञः सर्वतः प्रभुः सर्वभूतानगम्भीशः सर्वसाक्षी परात्परः शक्तः कर्तुमकर्तुं च ह्यन्यथा कर्तुमीश्वरः विना नदीप्रवाहेन नास्य दृष्टमन्नं भवेत् लोकानां तु सुखं नास्ति मधुरादेशवासिनाम् इति निश्चित्य मनसा शरणागतवत्सलः सर्वलोकोपकाराय कुण्डोदरहिताय च स्वगभर्दस्थितां गङ्गां पवित्रां पापहारिणीम् एवं प्राह महेशानो देवदेवस्त्र्यम्बकः हे देवी गङ्गे सुभगे मत्प्रिये सर्वमङ्गले महाप्रवाहरूपेण मदीये मधुरापुरे समागच्छ महावेगात् सत्यस्त्वं लोकपावने इति देववच श्रुत्वा गङ्गादेवी हरिद्वरा प्रार्थयामास देवेशं श्रीमन्हालास्य नायकम् भगीरथप्रार्थनया पुरा भगवता त्वया प्रवर्तिताहं लोकेऽस्मिन् महापापप्रशान्तये इदानीमपि भूतेश भूतानुग्ररहेतवे अहमाज्ञापिता चास्मि भूयः सर्वहिताय च महापापहरा चास्मि सर्वत्राहं त्वदाज्ञया तथापि काश्यां प्रतिता तव सारूप्य दास्म्यहम् दुर्लभं तव सायुज्यं दातुं शक्ता यथात्र तु ब्रह्महत्याति पापग्नि तथा मे कुर्वनुग्रहम् इति सम्प्रार्थितो देव्या गङ्गया सोमसुन्दरः प्रागगम्भीरया वाचा सर्वानुग्रहतत्परः साधु साधु महाप्राज्ञे त्वया प्रोक्तमिदं वचः शृणु कल्याणि मद्वाक्ययं संसारोद्धारणक्षमम् समष्टिविद्यानगरे सर्वाज्ञातमोऽनुते सर्वत्र दृष्टमात्रेण सर्वपापहरा भव स्नानमात्रेण सर्वेषां सर्वसौभाग्यदा भव प्रयच्छ पानमात्रेण विद्यामज्ञानहारिणीम् पुनर्मे मूललिङ्गस्य स्वयंभूतोत्तमस्य च हालाशेश्वरसंज्ञस्य साम्बस्य करुणानिधे सन्निधिं प्राप्य स्वेषां जनानां दृष्टमात्रतः दातुं सर्वान् च कामान् च शक्ता भव सरिद्वरे स्नानमात्रेण सायुज्यं मदीयं दातुमर्हसि त्वत्तीरे यानि कर्माणि विद्युक्तानि कृतानि हि तानि सायुज्यमुक्तेश कारणानि न संशयः काश्यां विश्वेश्वराख्यस्य ममाग्रे स्नानतस्त्वयि यत्फलं चात्र हालास्ये तथोऽधिकतमं फलम् इति दत्त्वा वरं तस्यै गङ्गायै वृषभध्वजः पुनराज्ञापयामास समागच्छेति सत्वरम्
इद्यां देवदेवस्य लब्ध्वा चामरनिम्नघा महाप्रवाहवेगाभ्यां महाद्भुतवती सती दुङ्गैस्तरङ्गहस्तैश्च पुष्पितान् पार्श्वगान् द्रुमान् उत्पाद्य भ्रामयित्वा तान् समायाति तरङ्गिनी स्वयं स्वभावतः शुभ्रा गङ्गा सर्वसरिद्वरा प्रवाहवेगदाकृष्टपे नोपरि निवासिनां पन्नघानां प्रभभाभिश्च तत्पानामणिदीप्तिभिः सरस्वत्या यमुनया सङ्गेदवे विराजिता धीरतृग्मेभ्य पतितैः पुष्पैर्निपीडिता सती द्यौरिव प्रबभौ सा च ज्योतिर्गणविराजिता धीरोभयविसंसर्भिः पुष्पद्रुमनिपातितैः सुमनोभिः सुगन्धात्यैर्वासिता शीतलानिलैः पूगपुण्णागमालादि सम्पत्तिस्पर्शसौरभैः पेनिलाभीषणस्वानाकूलग्रिदृश्यते स्म सा तदा सुन्दरपान्द्येश सर्वभूतहिते रतः कुण्डोदरं समालोक्य किञ्चित् स्मित्वा कटाक्षतः प्रेषयामास पातुश्च प्रवाहं तन्नदीभवम् तदा विस्मयमापन्नो भूतगुण्डोदरो बली नमस्कृत्य महादेवम् उत्प्लद्योद्ब्लत्य वेगतः गत्वा नदीप्रवाहञ्च पुरस्कृत्य स्वयं स्थितः महता वपुषा तेन जनयन् जनविस्मयम् विवृतं वदनं कृत्वा महागह्वरसन्निभम् बाहुभ्यां विस्तृताभ्यां च निरन्त्रं तां नृध्य च क्षणात् सवालुकाशेषं पपोस्फीतं नदीजलम् व्यस्यमयन्त तदा सर्वे दृष्ट्वा भूतविचेष्टितम् सोऽभ्युत्थाय नदीं भित्त्वा महापूरतरङ्गिणीं सत्यसन्निधिमागत्य सर्वभूताधिपस्य च गुण्डोदरत्वं सन्त्यज्य दर्शयन्नुन्नतोदरम् विद्यया वाप्तया सत्यः सरिन्मुख्याम्बुपानतः तुष्टावसाञ्जलिर्भूत्वा भूदशं मुदिदाशयः कुण्डोदरस्तुतिः शैलाधीशसुता सहाय सकलां न्यायान्तवेद्यप्रभो शूलास्राग्रविधारितान्तकसुरारधीन्द्रवक्षस्थल कालातीतकलाविलासकुशल त्रायेत ते सन्ततं हालाशेषकृपाकटाक्षलहरी मामापदामास्पदम् कोलाचच्छदरूपमाधवसुरज्येष्ठादिधुराङ्घ्रिका आनीलार्ताङ्गनिशेषनिर्जरधुनी बाष्पजडान्मण्डल कैलासचलश्वासकार्मुकधर त्रायेत ते सन्ततं हालाशेषकृपाकटाक्षलहरी मामापदामास्पदम् पालाक्षिप्रभवप्रभञ्जनसखप्रोत्ये स्फुलिङ्गचडा तूलानन्यजचारुसंहनन सन्मीने क्षणावल्लभ शैलादिप्रमुखैर्घनैः स्तुतगुण त्रायेत ते सन्ततं हालाशेषकृपाकटाक्षलहरी मामापदामास्पदम् मालाकल्पितमालुदानपणसन्माणिक्यभास्वत्तनो
मूलाधारजगत्त्रयस्य मुरजिन्नेत्रारविन्दाश्रित सालाकारभुजसहस्रगिरिश त्रायेत ते सन्ततम् हालाशेषकृपाकटाक्षलहरी मामापधामास्पदम् बालादित्यसहस्रकोटिसदृशोऽद्यत्वेगवत्यभगा वेलादिरविकारनिष्ठविपुतस्रोतस्विनी शेखर बालावर्ण्यकवित्वभूतिसुखद त्रायेत ते सन्ततम् हालाशेषकृपाकटाक्षलहरी मामापधामास्पदम् कीलाळवणिभावकनिलन बश्चन्द्रार्गयज्वाकृते कीलानेकसहस्रसङ्कुलशिखिस्तम्भस्वरूपामित शैलादिष्टगृहाङ्गना विभवद द्रायेत ते सन्ततम् हालाशेषकृपाकटाक्षलहरी मामापधामास्पदम् लीलाताञ्जलिमेकमेव चरतां साम्राज्यलक्ष्मीप्रद स्थूलाशेषचराचरात्मकजगत् स्तूनाश्रमूर्ते गुरो तालाङ्कानुजफल्गुणप्रियकर त्रायेत ते सन्ततम् हालाशेषकृपाकटाक्षलहरी मामापधामास्पदम् हालास्यागतदेवदैत्यमुनिसङ्गीतापदानत्वनत् स्थूलाकोटिमनोहराङ्घ्रिकमलानन्दापवर्गप्रद श्रीलीलाकरपद्मनाभवरद त्रायेत ते सन्ततम् हालाशेषकृपाकटाक्षलहरी मामापधामास्पदम् हेलानादरमोहतः कपटतो यद्वा कटम्बाडवी हालास्यादिपदिष्टमष्टगमितं सर्वेष्टसन्दोहनम् आलापानपलान् विहाय सततं सङ्कीर्तयन्दिहये ते लाक्षार्त्रपादपलाभिरगिलान् भोगान् लपन्ते सदा एवं स्तोत्रेण सन्तोष्य स भूतो भूतनायकम् शिरस्याञ्जलिमादाय शिवस्य चरणाब्जयोः निधाय विमले नेत्रे दूष्णीं तिष्ठति भक्तितः देवता सार्वभौमश्च तदा सुन्दरनायकः भूतमालोक्य सुप्रीतः प्राह गम्भीरया गिरा कुण्डोदरप्रसन्नोऽस्मि भक्त्या स्तुत्या च ते धुना मम भूतगणानां च त्वमेघाधिपतिर्भव त्वन्नामस्मरणान् नृणां क्षुद्रुत्पादा विनश्यतु त्वं तु मत्सन्निधौ नित्यं तिष्ठ सर्वगणाग्रणीः इत्युक्त्वा प्रेषयित्वा तां कुण्डोदरमुमाधवः तटातकाख्यया देव्या सुमीनाक्ष्या समन्वितः तौर्यत्रिकविज्ञोदेन सुखेनास्ते सुसंसदि एवं निर्वर्त्य कल्याणं देवेश पाण्ड्यभूपतिः राजं चकार सुप्रीत्या विधिवन्निधि तत्परः इति नद्या वेगवद्या समुत्पत्तिप्रकीर्तिता शिवगङ्गेति तां प्राहुः केचित् मुनिपुङ्गवाः अन्ये वेगवदित्येके शिवज्ञानधीति च विलम्बितेति च प्राज्ञाः कृतमालेति चेतरे सरितां प्रवरामेवं वर्णयन्ति विचक्षणाः यो वा को वा सकृत् स्नाति शिवज्ञाननदीजले
शिवज्ञानोटुभं लब्ध्वा सत्यसंसारसागरम् तीर्त्वा शङ्करसायुज्यं लभते नात्र संशयः भुक्त्वा ततन्नमखिलं कबलैश्चतुर्भिः कुण्डोदरे सपदि तत्र पिपासयार्ते आहूयते स्म वरवेगवति प्रवाहो येनैव दागशमनाय शिवस्य नोऽव्यात् इति लीलामष्टमीं च यः शृणोति सकृन्नरः क्षुद्रुत्पादविनिर्मुक्तः सर्वसौभाग्यमाभ्यसः भूत्वात्र विपुलान् भोगान् प्राप्नोत्यन्ते परां गतिम् इति श्रीस्कान्ते महापुराणे अगस्त्यसंहितायां हालास्यमाहात्म्ये अन्नकर्धापगनयनम् इति 12. नमः पार्वतीपतये हर हर महादेवा தென்னாடுடைய சிவனே போற்றி எந்நாட்டவர்க்கும் இறைவா போற்றி போற்றி ஓம் நம சிவாய திருச்சிற்றம்பலம்